इस ऋग्वेद से सब पदार्थों की स्तुति होती है, अर्थात ईश्वर ने जिसमें सब पदार्थों के गुणों का प्रकाश किया है। इसलिए विद्वान लोगों को चाहिए कि ऋग्वेद को प्रथम पढ़ के उन मंत्रों से ईश्वर से लेके पृथ्वी पर्यंत सब पदार्थों को यथावत जान के संसार में उपकार के लिए प्रयत्न करें। ऋग्वेद शब्द का अर्थ यह है कि जिससे सब पदार्थों के गुणों और स्वभाव का वर्णन किया जाए वह ऋग, और वेद अर्थात जो यह सत्य सत्य ज्ञान का हेतु है। इन दो शब्दों से ऋग्वेद शब्द बनता है। अग्निमीड़े यहाँ से लेके यथा वह सुसहासति इस अंत के मंत्र पर्यंत ऋग्वेद में 8 अष्टक और एक एक अष्टक में 8-8 अध्याय हैं। सब अध्याय मिलके 64 होते हैं। एक एक अध्याय की वर्ग संख्या कोष्ठों में पूर्व लिख दी है और 8 अष्टक के सब वर्ग 2024 होते हैं तथा इसमें 10 मंडल हैं। एक एक मंडल में जितने जितने सूक्त और मंत्र हैं सो बताते हैं। प्रथम मंडल में 24 अनुवाक और 191 सूक्त तथा 1976 मंत्र। दूसरे मंडल में 4 अनुवाक, 43 सूक्त और 429 मंत्र। तीसरे मंडल में 5 अनुवाक, 62 सूक्त और 617 मंत्र। चौथे मंडल में 5 अनुवाक, 58 सूक्त, 589 मंत्र। पांचवें मंडल में 6 अनुवाक, 87 सूक्त, 727 मंत्र। छठे में 6 अनुवाक, 75 सूक्त, 765 मंत्र। सातवें मंडल में 6 अनुवाक, 104 सूक्त, 841 मंत्र। आठवें में 10 अनुवाक, 103 सूक्त और 1726 अर्थात 1726 मंत्र। नवमें में 7 अनुवाक, 114 सूक्त और 1097 मंत्र। और दशम मंडल में 12 अनुवाक, 191 सूक्त और 1754 मंत्र हैं तथा दशों मंडलों में 85 अनुवाक, 1028 सूक्त और 10,589 मंत्र हैं। सब सज्जनों को उचित है कि इस बात को ध्यान में कर लें कि जिससे किसी प्रकार का गड़बड़ न हो। अतः ऋग्वेद भाषा भाष्य। अथ प्रथमं मंडलम प्रथमं सूक्तम्। अग्निमीडे पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नदातमम्। अग्निः पूर्वे विऋषिभिरिड्यो नूतनैरुता स देवाय हवक्षते। अग्निनारहिमश्नवत्पोषमेव दिवे दिवे यशसं वीरवत्तमम्। अग्नेयं यज्ञमध्वरं विश्वतः परिभूरसि स इद्देवेषु गच्छति। अग्निर्होता कविक्रतुः सत्यश्चित्रश्रवस्तमः देवो देवे विरागमात्। यदङ्गदाशुषे त्वमग्ने भद्रं करिष्यसि तवेतत् सत्यमङ्गिरः। उपत्वाग्ने दिवे दिवे दोषावस्तर्धिया वयम् नमो वरन्त एमसे। राजन्तमध्वराणां गोपामृतस्य दीदिविम् वर्धमानं स्वेदमे। सनप्तिदेव सूनवे अग्ने सोपायनो भव सजस्वानः स्वस्तये। अथ द्वितीयं सूक्तम्।
वायवायाहि दर्शते मे सोमा अलङ्कृता तेषां पाहि श्रुदेहवम् वाय उक्तेभिर्जरन्ति त्वामच्छाचरितारः सुतसोमार्विदः वायु तव प्रपृञ्चति धेनाजिगाति दाशुषे रुचि सोमपीतये इन्द्रवायु इमे सुता उपप्रयोभिरागतम् इन्दवो वामुशन्तिः वायविन्द्रश्च चेततः सुतानां वाजिनीवसु तावायातमुपद्रवात् वायविन्द्रश्च सुन्वत आयातमुपनिष्कृतम् मक्ष्वित्था धिया नरा मित्रम् मुवे पूतदक्षम् वरुणम् च रिषादसम् धियम् कृता चिंसादन्ता ऋतेन मित्रा वरुणा वृता वृथा वृतस्पृशा क्रतुम् म्रियन्तमासाते कवीनो मित्रा वरुणा तु विजाता उरुक्षया दक्षम् ददाति अपसम् अथ तृतीयं सूक्तम् अश्विनाय ज्वरीरिषो द्रवत्पाणि सुभस्पति उर्वराचनस्य तम् अश्विना पुरुदंससा नरासवीरया धिया धिष्ण्यावनतम् गिरः दस्रायुवा कवत्सुता नासत्यावृक्तवर्षः आयातम् रुद्रवर्तनी इन्द्राया हि चित्रपालो सुता हि मित्वायवः अण्वीभिस्तना पूतासः इन्द्राया हि देशितो विप्रजूतः सुतावतः उपब्रह्माणि वागतः इन्द्राया हि तूतुजान उपब्रह्माणि हरिवः सुते दधिस्वनश्यनः ओमासस्यर्षणीधृतो विश्वे देवा समागता दास्वांसो दासु सत्सुतम् विश्वे देवासु अप्तुरस्सुतमागन्ततूर्णयः उष्ट्रा इव स्वसराणि विश्वे देवासु वस्त्रिता हिमायासु वध्रुवा वेदम् जुषन्तवन्नयः पावकारः सरस्वती वाजेभिर्वाजिनीवती यज्ञम् वष्टु धियावसो चोदयित्रे सुनृतानाम् चेतन्ते सुमतीनाम् यज्ञम् दधे सरस्वती महोवर्णः सरस्वती प्रचेतयति केतुना धियो विश्वा विराजति अथ चतुर्थं सूक्तम् सुरूपत्वित्नुमूतये सुदुगामि भगोदुहे जुहूमसिद्ध्य विद्यवे उपनः स वनागहि सोमस्य सोमपापिब गोदायिद्रेवतो मदः अथाते यन्तमानां विद्यामसुमतीनां मानो अधिक्यागहि हरिः विग्रमस्थितमिन्द्रम् पृच्छा विपश्चितम् यस्ते सखिभ्यावरम् उत ब्रुवन्तु नो निलो निरन्यतश्चिदारता दधान इन्द्र विद्युवः उत नः सुभगारिर्भोजेयुर्दस्मकृष्टयः स्यामेदिन्द्रस्य शर्मणि एमासु मासवे वरयज्ञश्रियम् निमादनम् पदयन्मन्दयत्सखम् अस्य भित्त्वा शतक्रतो घनो वृत्राणामभवः प्रावो वाजे सुवाजिनम् तन्त्वा वाजे सुवाजिनम् वाजयामः शतक्रतो धनानामिन्द्रसातये यूरायो वनिर्महान् सुपारः सुन्वतः सखा तस्मा इन्द्राय गायत अथ पञ्चमं सूक्तम्
आद्वैता निषीदतेन्द्रमभिप्रगायत सखायस्तोमवाहसः पुरुतमं पुरूणामीशानं वार्याणाम् इन्द्रं सोमे सचासुते सघानो योगः भुवत्सराये सपुरन्द्याम् भमध्वाजेभिरासनः यस्य संस्थेन वृण्वते हरिसमत्सु सत्रवः तस्माइन्द्राय गायत सुतपाग्ने सुता इमे सुचयो यन्ति वीतये सोमासो दद्यासिरः त्वं सुतस्य पीतये सद्यो वृद्धो अजायत इन्द्रज्येष्ठाय सुक्रतो आत्वा विशन्त्वा सवः सोमास इन्द्रगिर्वणः सन्ते सन्तु प्रचेतसे त्वां स्तोमा अभिवृतं त्वामुक्ता शतक्रतो त्वां वर्धन्तु नो गिरः अक्षितो दिस्सनेतिमं वाजमिन्द्रः सहस्रिणम् यस्मिन् विश्वानि पुंस्या मानो मर्ता विद्रुहन्त नूनामिन्द्रगिर्वणः ईशानो यवयावदम् अथ षष्ठं सूक्तम् युञ्जन्ति प्रज्ञमरुषं चरन्तं परितस्तु सः रोचन्ते रोचनादिभिः युञ्जन्त्यस्य काम्या हरिविपक्षसारथे शोणाधिष्णो निवासा एतुं कृण्वन्नकेतविपेषो मर्या अपेशसे समुसद्भिरजायता आदः स्वनामनो पुनर्गर्भत्वमेरिरे दधानानामयज्यम् वेडुचिदारुजत्तुभिर्गुहाचिदिन्द्रवन्निभिः अविन्दौ श्रियानो देवयन्तो यथामतिमच्चाभिदध्वसुं गिरः महामनुषतश्रुतम् इन्द्रेण संविदृक्षसे सञ्जग्मानो अभिभ्युषा मन्दूसमानवर्चसा अनवद्यैरविद्युभिर्मखः सहस्वदर्शति गणैरिन्द्रस्य काम्यै अतः परिज्मन्नागहि दिवो वारोचनादधि समस्मिन् वृञ्जते गिरः हितो वा साति भीमहि दिवो वा पार्थिवादधि इन्द्रं महो वा रजसः अथ सप्तमं सूक्तम् इन्द्रमिद्गाथिनो बृहदिन्द्रमर्केभिरर्किणः इन्द्रं वाणीरनुषता इन्द्र इद्धर्यो स च सम्मिश्लः वचो युजा इन्द्रो वज्री हिरण्यया इन्द्रो दीर्घाय चक्षसा सूर्यं रोहयद्दिवे दिगोभिरद्रिमैरयात् इन्द्रवाजेषु नो वव सहस्रप्रदनेषु च उग्र उग्राभिरुदिभिः इन्द्रं वयं महादन इन्द्रमर्भि अवामहे युजं वृत्रेषु वज्रिणम् स नो विषन्नमुं चरुं सत्रादावन्नपावृधि अस्मभ्यमप्रतिस्कुतः तुञ्जे तुञ्जे य उत्तरे स्तोमा इन्द्रस्य वज्रिणः न विन्देयस्य सुष्ठुतिम् वृषायो देववंशः कृष्टिर्यत्योजसा ईशानो अप्रतिस्कुतः य एकशर्षणीनां वसूनां विरज्यते इन्द्रः पञ्चक्षिलीनाम् इन्द्रं वो विश्वतस्परि हवामहे जनेभ्यः अस्माकमस्तु केवलः अथ अष्टमं सूक्तम् इन्द्रसारसिं रहिं सजित्वानं सदा सहं वर्षिष्ठमूर्तये वरा नियेन मुष्टिहत्यया निवृत्तारुणधामहे भूतासो न्यर्वता इन्द्रद्भूता सा वयं वज्रं गणादधीमहि
जयेम संयुधिस्पृतः वयं सूरेभिरस्त्रिभिरिन्द्र त्वया युजा वयं सासय्याम पृतन्यतः महा इन्द्रः परशरो महित्वमस्तु वज्रिणे द्यौर्णप्रतिनासवः समूहे वायासतनस्तोकस्य सनितौ विप्रासो बाधियायवः यः कुक्षिः सोमपातमः समुद्रैव पिन्वते ऊर्वीरापो न काकुतः एवायस्य सुनृता विरप्सि गोमतीमहि पक्वा शाखा न दासुषे एवाहि ते विभूतय ऊतय इन्द्रमावते सद्यश्चित्सन्ति दाशुषे एवायस्य काम्या स्तोम उक्तं च संस्या इन्द्राय सोमपीतये। नौवां सूक्त। अथ नवमं सूक्तम्। इन्द्रे मत्स्यन्दसो विश्वे सोमपर्वभिः महाभिष्टिरोजसा हेमेनं सृजतासुते मन्दिमिन्द्राय वन्दिने चक्रिं विश्वानि चक्रये मत्स्वासु चिप्रमन्दिभिः स्तोमेभिर्विश्वचर्षणे सचैषु समरेष्वा अश्रिग्रमिन्द्रते गिरः प्रदित्वामुदहासता अजोषा वृषभं पतिम् सञ्चोदय चित्रमर्वाग्राद इन्द्रवरेण्यम् असदित्ते विभुप्रभो अस्मान् सुतत्र चोदयेन्द्रायैरवस्वतः तु विद्युम्न यशस्वतः संगोमदिन्द्रवाजवदस्मे पृथुश्रवो बृहत् विश्वायुर्दैयक्षितम् अस्मे देहि श्रवो बृहद्युम्नं सहस्रसातमम् इन्द्रदारथिनीरिषः वसूरिन्द्रं वसुपतिं गीर्भिर्गृणन्तरिग्मियम् होमगन्तारमोदये सुते सुतेन्योकसे बृहद्बृहदैदरी इन्द्राय सुसमर्चते। अथ दशमं सूक्तम्। गायन्ति त्वा गायत्रिणो अर्चन्त्यर्कमर्गिणः ब्रह्माणस्त्वा शतक्रतौ ध्वंसमिव येमिरे यत्सानो सानुमारुवद्भूय स्पष्टतत्त्वम् तदिन्द्रो वर्धं चेतति यूथेन वृष्णिरेजति युक्ष्वाहि केशिना हरिवृषणा कक्ष्यप्रा अदान इन्द्र सोमपा गिरामुपश्रुतिं चरा ये हि स्तोमाविश्वराभिगृणीयारुवा ब्रह्मचनो वसु सचेन्द्र यज्ञं च वर्धया उक्तमिन्द्राय संस्यं वर्धनं कुरु निश्चिते सक्रो यथा सुतेषु नूरारणत्सख्येषु च तमित्सखित्वमीमहे तं रायेतं सुवेदे सचक्रौ धनः सकदिन्द्रो वसुदयमानः सुविवृतं सुनिरजमिन्द्रत्वादातमिद्यसः गवामपव्रजं हृदि कृणुष्वरानुवद्रिवः न हि त्वा रोदसी उभेरिगायमाणमिन्वतः येषः सर्वतीरपः सङ्गास्मभ्यं दूनुहि आश्रुत्कर्णश्रुतीयवं नूचिद्दधिष्वमे गिरः इन्द्रस्तोममिमं मम कृष्वायुजश्चिदन्तरम् विद्माहि त्वा वृषन्तमं वाजेषु हवनश्रुतम् वृषन्तमस्य हूमाहूतिं सहस्रसातमाम् पातु न इन्द्रकौशिकमन्दसानश्रुतं पिब नव्यमायुप्रसूतिरकृधि सहस्रसां ऋषिम् परित्वा गिर्वणो गिरहिमा भवन्तु विश्वतः वृद्धायुमनुवृद्धयो जुष्टा भवन्तु जुष्टयः। 11वां सूक्त।
अथ एकादशं सूक्तम् इन्द्रं विश्वा अभिवृतं समुद्रगजसं गिरः रथितममृतीनां वाजानां सत्पतिं पतिम् सच्चेत इन्द्रवाजिनो मा भीमस वसस्पते त्वामभिप्रणोनुमो जेतारमपराजितम् पूर्वेरिन्द्रस्य राजयो न विदस्यन्त्यूतया यदि वाजस्य गोमदस्तोत्रिभ्यो मंहते मगम् पुराम्यन्दुर्युवा कविरमितौ अजायत इन्द्रो विश्वस्य कर्मणो धर्ता वज्रे पुरुश्रुतः संवलस्य गोमतो अपावरद्रिवो बिलम् त्वां देवा बिभ्युषस्तुज्यमाना सहाविषुः तवाहं सूररातिभिप्रत्ययायं सिन्धुमावदन् उपातिष्ठन्त गिर्वणो विदुष्टे तस्य कारवः मायाभिरिन्द्रमायिनं त्वं शुष्णमवातिरः विदुष्टे तस्य मेदिरास्तेषां स्रवंस्युत्तिरा इन्द्रमीशानमोजसा विस्तोमा अनुशता सहस्रं यस्य रातयो तवासन्ति भूयसी 12वां सूक्त। अथ द्वादशं सूक्तम् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निं हवीमभिः सदा हवन्त विश्वतिम् हव्यवाहं पुरुप्रियम् अग्ने देवा यावः दज्जानो वृक्तपर्षे असि होता न ईड्यः तांशतो विबोधय यदग्ने यासि दूत्यम् देवैरासत्सि पर्षे हृताः वनलीलिव प्रतिस्परिशतोदः अग्ने त्वं रक्षस्विनः अग्निनाग्निः समिद्यते कविर्गृहपतिर्युवा हव्यवाजुह्वास्यः कविमग्निमुपस्तु हि सत्यधर्माणमध्वरे देवममेव चातनम् यस्त्वामग्ने अविस्पतिर्दूतं देव सपर्यते तस्य स्म प्राविता भव यो अग्निं देववेतये हविष्मा विवासते तस्मै पावकमिडया स नः पावकते दिवो अग्ने देवा इहावः उपयज्यं भविष्यनः सरस्तवानावर गायत्रेण नवीयसा रयिं वीरवतीमिषम् अग्ने शुक्रेण शोचिषा विश्वाभिर्देवहूतिभिः इमं स्तोमं जुषस्वनः 13वां सूक्त। अथ त्रयोदशं सूक्तम् सुसमिद्धो नावह देवाग्ने हविष्मते होतः पावकयक्षिचा मधुमन्तं तनूनपाद्यज्यं देवेषु नः कवे अद्याकृणुहि पीतये न रासंसमिह प्रियमस्मिन् यज्ञ उपह्वये मधुजिह्वम् अविष्कृतम् अग्ने सुगतमेरदे देवाईडिता वा असि होता मनुर्रितः श्रीणीतपर्रिरानुषघृतपृष्ठं मनीषिणः यत्रामृतस्य चक्षणम् विश्रयन्तामृतावृतो द्वारो देविरसस्यतः अद्यानूनं च यष्टवे नक्तोषासा सुपेशसास्मिन् यज्ञ उपह्वये इदं नो वर्रिरासदे तासु जिह्वा उपह्वये होतारा देव्या कवे यज्ञं नो यक्षतामिमम् इडा सरस्वती मयि दिश्रो देवीर्मयो भुवः वर्रिस्सीदन्त्वश्रितः यद्वष्टारमग्र्यं विश्वरूपमुपह्वये अस्माकमस्तु केवलः
अवसृजा वनस्पति देवदेवेभ्यो हविः प्रदातुरस्तु चेतनम् स्वाहा यज्ञं कृणोतनेन्द्राय यज्वनो गृहे तत्र देवा उपभये। 14वां सूक्त। अथ चतुर्दशम सूक्तम्। दैभिरग्ने दुगो गिरो विश्वे विश्वमपीतये देवेभिर्याहि यक्षि च आत्वा कण्वा आहूषद गृह्णन्ति विप्रते धियः देवेभिरग्नागये इन्द्रवायु बृहस्पतिं मित्राग्निं पूषणं भगम् आदित्यान् मारुतं गणम् प्रभो प्रियन्त इन्दवो मत्सरामादयिष्णवः रप्सामध्वशमूषदः ईडते त्वामवस्यवः कण्वासो वृक्तवर्षः अविश्वन्तो वरं कृतः मृतपृष्ठा मनोयुजो ये त्वा वहन्ति वह्नयः आदेवान् सोमपीतये तान्यदत्रारिता पृथु अग्ने पत्नी वतस्कृते मध्वस्सु जिह्वपायय ये यजत्राय ईड्यास्ते ते पिबन्तु जिह्वया मधुरग्ने वसत्कृते आकिं सूर्यस्य रोचनाद् विश्वान् देवा उषर्बुधः विप्रो देह वक्ष्यति विश्वे विश्वम्यं मद्भग्न इन्द्रेण वायुना पिबामित्रस्य धामभिः त्वं मोता मनुर्ऋतु अग्ने यज्ञेषु सीदसि सीमं नो अध्वरं यज युक्ष्वाय ऋषिरते हरितो देवरोहितः ताभिर्देवा इहावः। 15वां सूक्त। अथ पंचदशम सूक्तम्। इन्द्र सोमं पिबरितुना त्वा विशन्त्विन्दवः मत्सरासस्तदोकसः मरुतः पिबतरितुना पौत्राद्यज्जं पुनीतना यूयं मिष्टा सुदानवः अभियज्जं गृणीहिनो ग्रावो नेष्टः पिबरितुना त्वं मिरत्नदासि अग्निदेवा इहावः साधयायो निषुत्रिषु परिभूष पिबरितुना ब्राह्मणादिन्द्रराधसः पिबा सोमं ऋतुरनु तवेत्ति सख्यमस्त्रितम् युगं दक्षं घृतव्रतमित्रावरुणदूढवम् ऋतुना यज्ञमासाते द्रविणोदा द्रविणसु ग्रावहस्तासु अध्वरे यज्ञेषु देवमीडते द्रविणोदा ददातु नो वसूनि यानि शृण्विरे देवेषु दावनामहे द्रविणोदा पिपीषति जुहोत प्रजतिष्ठता ज्येष्ठाद्रितु विरिष्यत यत्वा तुरीयं ऋतुभिर्द्रविणोदो यजामहे अधस्मानो दधिर्भवा अश्विनापि वतं मधु दीप्त्यग्नि शुचिव्रता ऋतुना यज्ञवाहसा गारभत्येन सन्ति ऋतुना यज्ञनीरसे देवान् देवयते यजा। 16वां सूक्त। अथ षोडशम सूक्तम्। आत्वा वहन्तु हरयो वृषणं सोमपीतये इन्द्रत्वा सूरचक्षसः इमानानाघृतश्नुवो हरियो भवक्षतः इन्द्रं सुगतमे रथे इन्द्रं प्रादर्हवामः इन्द्रं प्रयत्यध्वरे इन्द्रं सोमस्य पीतये उपनस्सु तमागहि हरिभिरिन्द्रकेशिभिः सुते हित्वा हवामहे सीमं नस्तु ममागय्युपेदं सवनं सुतं दोरो न त्रिषितः पिबा इमे सोमास इन्दवः सुतासु अधिवर्षे ता इन्द्र सहसे पिबा
अयं ते स्तोमो अग्र्यो हृदि स्पृगस्तु सन्तमः अथा सोमं सुतं पिब विश्वमित्सवनं सुतमिन्द्रो मदाय गच्छति वृत्रः सोमपीतये क्षेमं नक्त्वा ममाप्रिण गोभिरश्वै शतक्रतो स्तवामत्वा स्वाद्यः 17वां सूक्त। अथ सप्तदशं सूक्तम्। इन्द्रावरुणयोरहं सम्राजोरवावृणे तानो मृडात ईदृशे गन्ताराहिस्तो हवसे हवं विप्रस्य मावतः धर्ताराचर्षणीनाम् अनुकामं तर्पयेथामिन्द्रावरुणराया तावां नेदिष्टमीमहे युवाकुहि सचीनां युवाकुसुमतीनां भूयामवाजदाव्नाम् इन्द्रः सहस्रदाव्नां वरुणः संस्यानां ऋतुर्भवत्युक्थः तयोरिदवसा वयं सनेम निच धीमहि स्यादुत प्ररेचनम् इन्द्रावरुणवामहं मुवे चित्राय राधसे अस्मान् सुजिग्युसस्कृतम् इन्द्रावरुणनूनु वांसि शासन्तेषु देष्वा अस्मभ्यं शर्म यच्छतम् प्रभामस्नोतु सुष्टुतिरिन्द्रावरुणयां मुवे यामृता ते सदस्तुतिम् 18वां सूक्त। अथ अष्टादशं सूक्तम्। सोमानं स्वर्णं कृणुहि ब्रह्मणस्पते कक्षेवन्तं यौषिजः यो रेवान् यो अमीवः वसुविद्पुष्टिवर्धनः सनशिशक्तुयस्तुरः मानः संसुवररुषो धूर्तिप्रणङ्मर्त्यस्य रक्षाणो ब्रह्मणस्पते सदा वीरो नरिष्यति यमिन्द्रो ब्रह्मणस्पतिः सोमो हिनोति मर्त्यम् त्वं तं ब्रह्मणस्पते सोम इन्द्रस्य मर्त्यम् दक्षिणापात्वं मसः सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यम् स निम्मेदामयाशिषम् यस्मादृतेन सिद्ध्यति यज्जो विपश्चितः शनः स दीनां योगमिन्वति आधृत्नोति हविष्कृतिं प्राञ्चं कृणोत्यध्वरम् पुत्रा देवेषु गच्छति न रासंसं सुदृष्टमम पश्यं सप्रथस्तमम् विभुन सद्ममकसम् 19वां सूक्त। अथ एकोनविंशं सूक्तम्। प्रतीत्यं चारुमध्वरं गोपीताय प्रभूयसे मरुद्भिरग्नागहि न हि देवो न मर्त्यो महस्तव क्रतुम्बरः मरुद्भिरग्नागहि ये महोरजसो विदुर्विश्वे देवासु अद्रुहा मरुद्भिरग्नागहि य उग्रार्कमान्यचूर्णा दृष्टा स ओजसा मरुद्भिरग्नागहि ये शुभ्राघोरवर्पसः सुक्षत्रासो रिषादसः मरुद्भिरग्नागहि ये नागस्यादिरोचने दिवि देवासासते मरुद्भिरग्नागहि यैङ्कयन्ति पर्वतान् तिरः समुद्रमर्णवम् मरुद्भिरग्नागहि आयेतन्मन्तिरस्विभिस्तिरः समुद्रमोजसा मरुद्भिरग्नागहि अभित्वा पूर्ववेदये सृजामि सौम्यं मधु मरुद्भिरग्नागहि 20वां सूक्त। अथ विंशं सूक्तम्। अयं देवाय जन्मने स्तोमो विप्रेभिरासया अकारिरत्नदातमः
य इन्द्राय वचो युजात दक्षुर्मनसा हरि समीभिर्यजमासत तक्षन्ना सत्याभ्याम् परिज्वानम् सुखम् रथम् तक्षन्तेनुम् सपर्दुघाम् युवानापितरा पुनः सत्यमन्त्रा ऋषूयवः निर्वभूविश्चक्रता सम्भूमदासु अग्मतेन्द्रेण च मरुत्वदा आदित्ये विश्वराजभिः उदत्यम् चमसम् नवम् द्रष्टुर्देवस्य निष्कृतम् अकर्त चतुरः पुनः तेनो रत्नानि दत्तनः तिरासाप्तानि सुन्वते एकमेकम् सुषष्टिभिः अधारयन्त वर्णयो अभजन्त सुकृत्यया भागम् देवेषु यज्ञियम् 21वां सूक्त। अथ एकविंशं सूक्तम्। येन्द्राग्नि उपव्येतयोरिस्तोममुष्मसि आसोमम् सोमपातमा तायज्ञेषु प्रशंसतेन्द्राग्निसुम्भता नरः ता गायत्रेषु गायता तामित्रस्य प्रशस्तय इन्द्राग्निता हवामहे सोमपा सोमपीतये उग्रासन्ता हवामः उपेदम् सवनम् सुतम् इन्द्राग्निये अगच्छताम् तामहन्ता सदस्पति इन्द्राग्नि रक्ष उब्जतम् अप्रजासन्त्वत्रिणः तेन सत्येन जागृतमधिप्रचेतु नेपदे इन्द्राग्नि शर्म यच्छतम् 22वां सूक्त। अथ द्वाविंशं सूक्तम्। प्रातर्युजा विबोधयास्विनावे अगच्छताम् अस्य सोमस्य पीतये यासुरता रथितमोभा देवा विविष्पृशा अश्विनाता हवामहे यावां कसा मधुमत्यश्विना सुनृतावते तया यज्ञम् मिमिक्षतम् नैवामस्ति दूरके यत्र रथेन गच्छतः अश्विना सोमिनो गृहम् हिरण्यपाणिमूतये सवितारमुपव्वये सचित्ता देवतापदम् अपाम्नपातमवसे सवितारमुपस्तुहि तस्य व्रतान्युष्मसि विभक्तारम् भवामहे वसोषित्रस्य राधसः सवितारम् निचक्षसम् सखाया निषीदत सवितास्तोम्योऽनुनः दाताराधांसि सुम्बते अग्ने पत्नीरिहावः देवानामुशतीरुपा त्वष्टारम् सोमपीतये आग्नाग्नयावसे होत्राम्यविश्वभारतीम् वरुत्रीम् दिषणाम् वः अभिनो देवीरवसा महाशर्मणा नृपत्नी अच्छिन्नपत्रा सचन्ताम् इन्द्राणिमुपव्वये वरुणालिम् स्वस्तये अग्नायिम् सोमपीतये महिद्यो पृथिवी जन इमम् यज्ञम् मिमिक्षताम् विप्रियाम् नो भरीमभिः तयोरिद्गृतवद्भयो विप्रारिहन्ति धीतिभिः गन्धर्वस्य ध्रुवे पदे शूना पृथिवी भवान्निक्षरा निवेशनी यच्छानः सर्वसप्रथः अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदम् विष्णुर्विचक्रमे त्रेधानि ददे पदम् समूढमस्य पांसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः अतो धर्माणि धारयन्
विष्णो कर्माणि पश्यत यतो व्रतानि पश्वसे इन्द्रस्य युज्यस्सखा तद्विष्णो परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जाग्रीवांसः समिन्दते विष्णोर्यत्परमं पदम् 23वां सूक्त। अथ त्रयोविंशं सूक्तम्। तीव्रासो मासागय्या शिर्वन्तः सुता इमे वायोतान् प्रस्थितान् पिबा उभा देवा दिवि स्पृशेन्द्रवायो हवामहे अस्य सोमस्य पीतये इन्द्रवायो मनोजुवा विप्राहवन्त ऊतये सहस्राक्षाधियस्पति मित्रं वयं हवामहे वरुणं सोमपीतये यज्ञानापूतदक्षसा ऋतेन या वृता वृता वृतस्य ज्योतिषस्पति तामित्रा वरुणाहुवे वरुणः प्राविता भुवन्मित्रो विश्वाभिरूतिभिः करतां न सुरादसः मरुत्वन्तं हवामः इन्द्रमासोमपीतये सयुर्गणेन त्रिम्पतो इन्द्रज्येष्ठा मरुद्गणा देवासः पूषरातयः विश्वे मम श्रुताहवम् हतवृत्रं सुदानव इन्द्रेण सहसायुजा मानो दुःसंसयिषत विश्वान् देवान् हवामहे मरुतः सोमपीतये उग्राहि वृष्णिमातरः जयतामिव तन्यदुर्मरुतामेति धृष्णुया यच्छुभं यातना नरः हस्काराद्विद्युतस्पर्यतो जाता अवन्तु नः मरुतो मृडयन्तु नः आपूषं चित्रवर्षमाग्रिणे धरुणं दिवः आजानष्टं यथा पशुम् उषा राजानमाग्रिणेरपगूढं गुहाहितम् अविन्दच्चित्रवर्षम् उतो समय्यमिन्दुभिः षड्युक्तानुशेषितात् गोवीर्यवं न चर्कृषात् अम्बयो यन्त्यध्वभिर्जामयो अध्वरीयताम् पिञ्चतिर्मधुनापयः अमूर्या उपसूर्यैयाभिर्वा सूर्यः सह तानो हिन्वन्त्यध्वरम् अपूदेविरुपह्वये यत्र गावः पिबन्ति नः सिन्धुभ्यः कर्त्वम् हविः अप्स्वन्तरमृतमप्सु भेषजमपामुतः प्रशस्तये देवा भवत वाजिनः अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निं च विश्वसम्भुवमापश्य विश्वभेषजे आपप्रणीत भेषजं वरुतं तन्वे मम ज्योक्ष्य सूर्यं दृशे इदमापप्रपातयत् किं च दुरितं मये यद्वाहमभिरुद्रोह यद्वाशे बहुतान्वितम् आपोवद्यान्वचारिषं रसेन समगस्महि पयस्वानग्नागहितं मासं सृजवर्चसा सम्माग्ने वर्चसा सृज सम्प्रजया समायुषा विद्युर्मे यस्य देवा इन्द्रो विद्यात् स ऋषिभिः 24वां सूक्त। अथ चतुर्विंशं सूक्तम्। कस्य नूनं कथमस्यामृतानं मनामहे चारुदेवस्य नाम को नो मय्यादितये पुनर्दत्पितरं च दृशेयं मातरं च अग्निर्वयं प्रथमस्यामृतानं मनामहे चारुदेवस्य नाम स नो मय्यादितये पुनर्दत्पितरं च दृशेयं मातरं च अवित्वा देव सवितरीशानं वार्याणां सदावन्भागमीमहे यश्चिद्दिग्रहित्वा भगस्व समानः पुरानिदः अद्वेषो हस्तयोर्दधे
भगवक्तस्य ते वयमुदसेम सभावसा मूर्धानं रायारवे नैते छत्रं न सहो न मन्युं वयस्यनामि पतयन्तापु नेमापूवनिविषं चरन्तिर्नैवातस्य प्रमिनन्त्यभ्वम् अबुध्ने राजा वरुणो वरस्योर्ध्वं स्तूपं ददते पूतदक्षः नीचीनास्तुरुपरि बुद्ध येषामस्मे अन्तर्निहिता केतवस्युः पूर्वं राजा वरुणशकार सूर्याय पन्तामन्वेतवाहो अपदेपादा प्रतिदातवेय कुरुतापवक्ता हृदयाभिदश्येत् सतं ते राजन् विषदः सहस्रमूर्वी कबीरा सुमतिष्ठे अस्तु बाधस्व दूरे निर्वृतिं पराजय कृतं चिदेन प्रमुमुग्ध्यस्मात् अमीय रिक्षा नेता स उच्चानक्तं ददृश्रे कुहचिद्दिवेयुः अदब्धानि वरुणस्य व्रतानि विचाकसश्चन्द्रमानक्तमेते तत्त्वायामि ब्रह्मणा वन्दमानस्तदा शास्त्रे यजमानो हविर्भिः अरीडमानो वरुणेह बोद्धिवृषन् आयुः प्रमोषिः तदिनन्नक्तं तद्दिवामय्यमाहुस्तदयं केतुर्हृदा विचष्टे सुनस्ये पूयमवद्गृहीतस्रुवस्मान् राजा वरुणो मुमुक्तो सुनस्ये भूयहुवद्गृहीतस्त्रिष्वादित्यं द्रुपदेषु बद्धः अवैनं राजा वरुणस्य सृज्यद्विद्वादब्धो विमुक्तुपासान् अवतेडो वरुण नमो विरवयज्येभिरीमहे हविर्भिः शयन्नस्मभ्यमसुरप्रचेता राजन्नेनांसि शिष्टतत्कृतानि उदुत्तमं वरुणपाशमस्मदवाधमं विमध्यमं शताय अथा वयमादित्यप्रदेतवानागसुवदितैः स्याम 25वां सूक्त। अथ पंचविंशं सूक्तम्। यच्चिद्दिते विशो यथा प्रदेव वरुणव्रतम् मिनीम सिद्ध्य विद्यवे मानो वदाय हत्नवीजीडानस्य रीरदः माहृणानस्य मन्यवे दिमृणी गायते मनोरथेरश्वं न सन्दितम् निर्विर्वरुणसीमहि पराहि मे विमन्यवः पतन्ति वस्य इष्टये वयो न वसतिरुपा तदा छत्रश्रियं नरमा वरुणं करामहे मृणीकायोरुचक्षसम् तरित्समानमासाते वेदन्ता न प्रयुच्छतः धृतव्रता यदाशुषे वेदायो वीणां पदमन्तरिक्षेण पतताम् वेदनावसमुद्रियः वेदमासो धृतव्रतो 12 प्रजावतः वेदाय उपजायते वेदवातस्य वर्तनी मुरोरिश्वस्य बृहतः वेदाये अध्यासते निशशाद घृतव्रतो वरुणपरस्त्यास्वा साम्राज्याय सुक्रतुः अतो विश्वान्यद्भुता चिकित्वा विपश्यते कृतानि याचकर्त्वा स नो विश्वाः सुक्रतुरादित्यः सुपथाकरात् प्रणायुंसितारिषात् निभ्रद्राभिर्मिरण्ययं वरुणो वस्तनिर्णिजम् परिष्पसु निषेदिरे नयं दीप्सन्ति दीप्सवो न दुर्वाणो जनानां न देवमभिमातयः उदयो मानुषेष्वा यदश्चक्रे असाम्या अस्माकमुदरेष्वा परामेयन्ति धीतयो गावो न गभ्युतीरनु इच्छन्ति रुरुजक्षसम् सम्नुवोचा वहै पुनर्यतो मे मध्वाभृतम् भूदेव चरसि प्रियम् दर्शं नु विश्वदर्शनं दर्शं रथमभिक्षमी एताजुषतमे गिरः
इमं मे वरुणश्रुति अवमद्या च मृडया त्वामवस्युराचके त्वं विश्वस्य मेदिरदिवः शग्मश्च राजसि सयामरिप्रतिश्रुति उदुत्तमं मुमुग्धिनो विपासं मध्यमं चिता अवादमानि जीवसे 26वां सूक्त। अथ षड्विंशं सूक्तम्। वसिष्वाहि मेद्य वस्त्राण्योर्जाम्पते सीमं नो वध्वरं यजा निहोतावरेण्यः सदाय विष्ठमन्मभिः अग्नेति विद्मता वचः आहिष्वासो नवे पिता पिर्यजत्यापये सखा सख्ये वरेण्यः आनो वर्रिषादसो वरुणो मित्रो अर्यमा सीदन्तु मनुषो यथा पूर्यहोतरस्य नो मन्दस्व सख्यस्य च इमाउषु श्रुति गिरः यच्चिद्दिशः स्वदातना देवं देवं यजामहे ते युद्धूयते हविः प्रियो नो अस्तु विश्वतिर्होता मन्द्रो वरेण्यः प्रिया स्वग्नयो वयम् स्वग्नयो हि वार्यं देवासो दधिरेचनः स्वग्नयो मनामहे अथानौ वयेषाममृतमर्त्यानां निरस्रन्तु प्रशस्तयः विश्वेभिरग्नि अग्निभिरिमं यज्ञमिदं वचः चनूरासः सूयः 27वां सूक्त। अथ सप्तविंशं सूक्तम्। अश्वं नत्वा वारवन्तं वन्दद्याग्निं नमोभिः सम्राजन्तमध्वराणाम् सगानः सूनुः पृथुप्रगामा शुशेवः मीढ्वास्माकं बभूयात् स नो दूराच्चासाच्च निमर्त्यादगायो पाहि सदमिद्विश्वायुः इममोऽसु त्वमस्माकं सनिं गायत्रं नव्यांसम् अग्ने देवेषु प्रवोचः आनो भज परमेश्वर वाजेषु मध्यमेषु शिक्षावस्सु अन्तमस्य विभक्तासि चित्रपानो सिन्धोरुर्मा उपाका सद्योदाशु शिक्षरसि यमग्ने पृत्सुमर्त्यमवाजेषु यञ्जुना सयन्ता शश्वतीरिषः न गिरस्य सान्त्यपर्येता कयस्य चेत् वायो अस्ति श्रवायः स वाजं विश्वचर्षणिरर्वद्भिरस्तु तरुता विप्रेभिरस्तु शनिता जराबोध तद्विविड्ढि विषे विषे अज्ञाय स्तोमं रुद्राय दृशीकम् स नो महानिमानो धूमकेतुः पुनश्चन्द्रः देवाजाय हिन्वतु स रेवाइव विश्वतिर्देव्यः केतुः शृणोतु नः उक्तैरग्निर्बृहद्भानुः नमो महद्भ्यो नमो अर्भकेभ्यो नमो युवभ्यो नमासिनेभ्यः यजाम देवान्यधिशक्नवाममाज्याय सत्सन् समावक्षिदेवा 28वां सूक्त। अथ अष्टाविंशं सूक्तम्। यत्र गावापृतुबुध्न ऊर्ध्वो भवति सोतवे उलूखलसुतानामवेद्विन्द्रजल्गुलः यत्र द्वाविव जगनाधिशमण्यापृता उलूखलसुतानामवेद्विन्द्रजल्गुलः यत्र नार्यपच्यवमुपच्यवं च शिक्षते उलूखलसुतानामवेद्विन्द्रजल्गुलः यत्र पन्तां विपद्मते रश्मिन्यमितवाइव उलूखलसुतानामवेद्विन्द्रजल्गुलः यच्चिद्दित्वं गृहे गृह उलूखलगयुज्यसे इहद्युमत्तमं वद जयतामि वदुन्दुभिः
उदस्मते वनस्पते वातो हि वात्यग्रमेत् अतो इन्द्राय पातवे सुनु सोममुलूखला आयुजीवाजसा तमातायुच्चा विजर्भृतः हरिः बान्धासि वप्सता तानो अद्य वनस्पतिरिश्वा विश्वे विसोत्रिभिः इन्द्राय मधुमत्सुतम् उच्छिष्टं चम्बूर्भर सोमं पवित्रास्त्रिजा निदेहि घोरधित्वचे 29वां सूक्त। अथ एकोनत्रिंशं सूक्तम्। एक। यच्चिद्दि सत्यसोमपानासस्ता इव स्मसि आतो न इन्द्र संशय गोष्वस्वेषु सुभृषु सहस्रेषु तुवीमघा क्षिप्रिन्वाजानां पते सजीवस्तवरंसना आतो न इन्द्र संशय गोष्वस्वेषु सुभृषु सहस्रेषु तुवीमघा निष्वापयामि तुदृशा स्वस्ताम बुध्यमाने आतो न इन्द्र संशय घोष्वस्वेषु सुभृषु सहस्रेषु तुवीमघा स संस्तुत्या हरातयो बोधन्तु सूररातयः आतो न इन्द्र संशय घोष्वस्वेषु सुभृषु सहस्रेषु तुवीमघा समिन्द्रगर्दभं मृडनुबन्तं पापयामुया आतो न इन्द्र संशय घोष्वस्वेषु सुभृषु सहस्रेषु तुवीमघा वदाति कुण्ड्रिणा च दूरं वातो वनादधि आतो न इन्द्र संशय घोष्वस्वेषु सुभृषु सहस्रेषु तुवीमघा सर्वं परिक्रोशं जयि जम्बया त्रिकलास्वम् आतो न इन्द्र संशय घोष्वस्वेषु सुभृषु सहस्रेषु तुवीमघा 30वां सूक्त। अथ त्रिंशं सूक्तम्। एक। आव इन्द्रं कृविं यथा वाजयन्तः शतक्रतुम् महिष्टं सिञ्च इन्दुभिः शतं वा यः शुचीनां सहस्रं वा समासिराम् हेतुनिम्नं न रीयते सम्यन्वदाय सुष्मिन हीनाय स्योदरे समुद्रो न व्यजोदरे अयमुदे समदसि कपूतैव गर्भधिम् वचस्तच्चिन्नौ वसे स्तोत्रं राधानां पते गिर्वाहो वीरयस्य ते विभूतिरस्तु सुनृता ऊर्ध्वस्थिष्ठान ऊतये अस्मिन् वाजे शतक्रतो समन्ये शुभ्रभावहे योगे योगे तवसरं वाजे वाजे हवामहे सखाय इन्द्रमूतये आगागमध्यतिश्रवत्सार्षिणी विरुतिभिः वाजे विरुपनुहवम् अनुप्रत्नस्यौकसो हुवेतु विप्रतिं नरम् यन्ते पूर्वं पिताहुवे तन्त्वा वयं विश्ववारासास्महे पुरुहूता सखेवसो चरित्रिभ्यः अस्माकं सिप्रणीनां सोमपासोमपाप्नां सखे वज्रिन् सखीनाम् तथा तदस्तु सोमपा सखे वज्रिन् तथा कृणु यथा तहुष्मशिष्टये रेवतीर्णस्तदमाद इन्द्रे सन्तु तु विवाजा शुमन्तो याभिर्मदेमा आगत्वात्मनाप्तस्तोत्रिभ्यो धृष्णवियानः ऋणो रक्षं न चक्रयो आयद्दुपश्यदग्रदवा कामं चरित्रीणां ऋणो रक्षं न सजीभिः सस्वदिन्द्र प्रोपृतद्भिर्जिगाय नारदद्भिः सहस्रसद्भिर्धनानि स नो हिरण्यरथं दंसनावान् सनः सनिता सरैः सनोवदात् आश्विनावस्वावत्येषा यातं सवीरया गोमदर्शा हिरण्यवात् समानयोजनो इव रतो दश्रावमद्यः समुद्रे अश्विनेयते यज्ञस्य मूर्धनि चक्रं रथस्य हेमतो परिद्यामन्यदीयते
कस्तौ शक्कदप्रिये भुजे मर्तो अमर्त्ये कं नक्षसे विभावरी वयं विधेयमन्मय्यान्तादापराकात् अश्विन चित्रेण ऋषि त्वं जे विरागैः वाजेभिर्दुहितर्दिवः अस्मे रयिं निधारय। 31वां सूक्त। अथ एकत्रिंशं सूक्तम्। त्वमग्ने प्रथमो अङ्गिरा ऋषिर्देवो देवानामभवः शिवः सखा तव व्रते कवयो विद्मनापसो अजायन्तमरुतो व्राजधिष्ठयः। त्वमग्ने प्रथमो अङ्गिरस्तमः कविर्देवानां परिभूषसि व्रतम् विभुर्विश्वस्मै भुवनाय मेदिरोद्धिमाताशयुक्कदिदाचिदाय वे। त्वमग्ने प्रथमो मातरिष्वन् आविर्भव सुक्रतूया विवश्वते अरेजेतां रोदसी होत्रिपूर्य सग्नो भारमयजो महो वसु। त्वमग्ने मनवेद्यामवासय पुरूरवसे सुकृते सुकृत्तरः स्वात्रेण यत्पितॄन्मुच्यसे पर्यात्वा पूर्वमरयन्ना परं पुनः। त्वमग्ने वृषभः पुष्टिवर्धन उद्यतसृजो भवसि स्रवाय्यः याहुतिं परिवेदा वसत्कृतिमेकायुरग्ने विशा विवाससि। त्वमग्ने वृजिनवर्तनिं नरं शक्मन् पिपर्षि विदते विचर्षणे यः सूरसाता परितक्मेदने दभ्रेभिश्चित् संवृता हंसि भूयसः। त्वं तमग्ने अमृतत्व उत्तमे मर्दं ददासि सवसे दिवे दिवे यस्तादृशाणो वयाय जन्मने मया कृणोसि पर्याच सूरये। त्वं नो अग्ने सनयेतनानां यरसं कारुं कृणुहिस्तवानः विद्यामकर्मापसानवेन देवैद्या वा पृथिवी प्रावतं नः। त्वं नो अग्ने पित्रोरुपस्था देवो देवेश्वरवद्य जाग्रिवे तनुकृद्बोधि प्रमदिश्चकारवे त्वं कल्याणवसु विश्वमोपिषे। त्वमग्ने प्रमतिस्त्वं पितासि नस्त्वं वयस्कृत्तवजामयो वयम् सन्त्वारायस्य दिनः संसहस्रिणः सुवीरं यन्ति प्रथमामदाभ्यः। त्वामग्ने प्रथममायुमाय वे देवाः कृण्वन्न उषस्य विश्वतिम् इडाम कृण्वन् मनुषस्य शासने मृदुर्यत्पुत्रो मम कस्य जायते। त्वं नो अग्ने तव देव पायुभिर्मघो नो रक्षतन्वस्य वन्द्या राधातो कस्य तनये गवामस्य निमेषं रक्षमाणस्तव व्रते। त्वमग्ने यज्जवे पायुरन्तरो अनिषङ्गाय चतुरक्षयिध्यसे यो रातःभ्यो अभ्रिकाय दायसे कीरेष्यन्मन्त्रं मनसा वनोषितम्। त्वमग्नौ रुशंसाय वागते स्पारं यद्रेक्नः परमं वनोषितात् आद्रस्य चित्प्रमतिरुच्यसे पितः प्रपाकं सासि प्रदिशो विदुष्टरः। त्वमग्ने प्रयत दक्षिणं नरं वर्मेव स्यूतं परिपासि विश्वतः साधुक्षद्मायोपसतौ स्यूनकृज्जीवयाजं व्यजते सुममादिवः। इमामग्ने शरणिं मिमृशो नैव मध्वानं यमगामदूरात् आपिप्पितः प्रमतिः सौम्यानं भृमिरस्य ऋषिकृन्मर्त्यानाम्। मनुष्वदग्ने अङ्गिरस्वदङ्गिरो ययाति वत्सधने पूर्ववच्छुचे अच्छयाय्यावः देव्यं जनमासादय पर्ऋषि यक्षिच प्रियम्। एतेनाग्ने ब्रह्मणा वा वृधस्व शक्ति वा यत्ते चक्रिमा विदावा उद प्रणेष्य विवस्यो वस्मान् सम्नस्त्रिजसु मत्या वाजवत्या। 32वां सूक्त। अथ द्वात्रिंशं सूक्तम्। इन्द्रस्य नो वीर्याणि प्रवोचं यानि चकार प्रथमानि वज्रे अहन्नैमन्वपस्तदर्ध प्रवक्षणा विनत्पर्वतानाम्। अहन्नैं पर्वते शिश्रियाणां त्वष्टस्मै वज्रं शौर्यं ददक्ष वाश्रायिव धेनवस्यन्दमाना अञ्जः समुद्रमवजग्मुरापः। वृषायमाणो अवृणीत सोमं त्रिगद्रुगेष्व बिभत्सु तस्य
आसायकं मघवादत्तवज्रमहन्नेनं प्रथमजामहीनाम् यदिन्द्रान् प्रथमजामहीनां मान्मायिनामविनः प्रोतमाया आत्सूर्यं जनयन्त्यामुषासं तादित्ना शत्रुं न किला विवित्से अहन्वृत्रं वृत्रतरं व्यंसमिन्द्रो वज्रेण मातावदेन स्कन्दांसीव कुलिशेन विरिक्नाय शैलौपपि पृथिव्या अयोध्येव दुर्मदाभिजुह्वे महावीरं तु विपादं मृजेशम् नातोरीदस्य तं हृदिं वदानं संरुजानां पिपिष इन्द्रशत्रुः अपादहस्तु अभृतन्यदिन्द्रमास्य वज्रमतिसानौ जगान विष्णो वज्रिप्रतिमानं बुभूषन् पुरुत्रावृत्रो वसयद्यस्तः नदं न भिन्नममुयाशयानं मनोरुहाणाधियन्त्यापः याश्चिद्वृत्रो महिना पर्यतिष्ठत्तासा महीपत्सुतः शिर्बभूव नीचावया भवद्वृत्रपुत्रेन्द्रो अस्यावदज्जवार उत्तरासूरधरः पुत्र आसीद्धानुषये सा वत्सानधेनुः अधिष्ठन्ति नाम निवेशनानां काष्ठानां मध्ये नेतं शरीरम् वृत्रस्य निन्यं विचरन्त्यापो दीर्घं तमाशयदिन्द्रशत्रुः दासपत्नीरै गोपातिष्ठन् निरुद्धापपणिनेव गावः अपाम्बिलमपि हितं यदासीद्वृत्रं जगन्वापतद्ववारा अस्यो वारो अपवस्तलिन्द्रशृगे यत्त्वा प्रत्यहं देव एकः अजयोगाजयसूरसोमभवाश्रिजः सर्दवे सप्त सिन्धून् नास्मै विद्युन्नतन्यदुशिषेतनयाम्यहमखिरध्रातुनिं च इन्द्रस्य यद्युदाते हि श्रोता परिभ्यो मघवाभिजिज्ञे अहैर्यातारं गमपश्य इन्द्रहृदि यत्ते जग्मुषो वीरगच्छत् नवचयन्नवतिं च श्रवन्ति श्येनो न भीतो अतरोरजांसि इन्द्रो यातो अवसितस्य राजा समस्य च शृङ्गिणो वज्रबाहो सेदुराजाक्षयति चर्षणेन मरन्नरेमिः परिता बभूव 33वां सूक्त। अथ त्रयस्त्रिंशं सूक्तम्। एकायामोपगव्यन्त इन्द्रमस्माकं सुप्तमतिं वा वृधाते अनामृणः कुविदादस्य रायो गवां केतं परमावर्जते नः उपेदहं धनधाम प्रदीतं जुष्टां नस्येनो वसतिं पतामि इन्द्रं नमस्यन्नुपमेभिरर्गर्यस्तोत्रेभ्यो अभ्यो अस्ति यामन् निसर्वसेन सुधीरसक्तसमर्योगायति यस्य वष्टि चोष्कूयमाण इन्द्रभूरिवामं मापणिर्भूरस्मदधिप्रवृद्धा बलिर्हृदस्युं दरिनं दरेण एकशरन्नुपसागेभिरिन्द्र धनुरदेविषु नक्तिव्यायन्नयज्वानः सनकाप्रेतिमीयुः पराजिच्छीर्षावभृजुस्त इन्द्र यज्वानो यज्वविस्पर्धमाना त्रयद्दिवो हरिवस्तातरुग्रनिरव्रतादमोरोदस्यो अयुत्सन्ननवद्यस्य सेना मया तयन्तक्षितयो नवग्वा वृषायुधो नवद्रयो निरश्च प्रविद्भिरिन्द्राच्युतयन्तायन् त्वमेतान्नुदतो जक्षतश्चायूदयो रजस इन्द्रपारे अवादहो दिवादस्युमुच्च प्रसुन्वतस्तु वतः संसमावः चक्राणासः परिणाम पृथिव्या हिरण्येन मणिना सुम्भमाना न हिन्वानासस्तितिरुस्त इन्द्रं परिष्वसु वददात् सूर्येण परियदिन्द्ररोदसी युगे भूर्जिर्महिना विश्वतस्येम् अमन्यमाना विमन्यमाने निर्ब्रह्मभिर्नमोदस्युमिन्द्र न ये दिव पृथिव्यान्तमापूर्णमायाभिर्धनदां पर्यभूवन् युजं वज्रं वृषभश्चक्र इन्द्रो निर्ज्योतिषा तमसोगादुक्षात्
अनुस्वदामक्षरन्नापुवस्य वर्धतमध्यानव्यानाम् सदृशीनेन मनसा तमिन्द्र ओरिष्टेन हन्मनाहन्न विद्युन् न्याविद्यतिलीभिषस्य दृढा विशिङ्गिणव विनशुष्णमिन्द्रः यावत्तरो मघवन्यावदोजो वज्रेण शत्रुमवधिपृतन्यूम् अभिषिद्मो अजिगादस्य शत्रुन् विदिग्भेन वृषभेणापुरो अभेत् संवज्रेणाशुजद्वित्रमिन्द्र प्रस्वमतिपतिरच्छासदानः आवकुत्समिन्द्र यस्मिन् चाकन् प्रावो युध्यन्तम् वृषभम् दशद्युम् सवच्युतो रेणुर्नक्षतद्यामुच्छेत्रेयो निशाय्यायतस्थो आवस्वम् वृषभम् तुभ्यासु क्षेत्रजेसे मघवन् चित्र्यङ्गाम् जोक्षिदत्र दस्ति मांसो वक्रं शत्रूयतामधरा वेदनाकः 34वां सूक्त। अथ चतुस्त्रिंशं सूक्तम्। निश्चिन्नो अद्यावपदम् न वेदसा विभुर्वां यावौदरातिरश्विना युगोरियन्तम् इम्येव वाससो अभ्यायम् सैन्या भवतम् मनीषिभिः त्रयःपवयो मधुवाहने रथे सोमस्य वीणामनुविश्वैद्विदुः त्रयः संवासस्कपिता सारभिर्निर्नक्तम् यासस्त्रिरश्विनादिपा समाने अन्त्रिरवद्यगोहना त्रिरद्ययज्जम् मधुराभिमीक्षतम् त्रिर्वाजपति ऋषो अश्विना युवम् दोषास्मभ्यमुषरश्च पिन्वतम् त्रिर्वर्तिर्यातम् त्रिरनुव्रते जने त्रिस्सुप्राप्ये त्रिदेव शिक्षतम् त्रीणान्त्यम् वातमश्विना युवम् त्रिप्रिक्षो अस्मे अक्षरेव पिन्वतम् त्रीणोरयिम् वातमश्विना युवम् त्रिर्देवदाता त्रिरुदावतम् दियः त्रिर्सोपगत्वम् त्रिरुतश्रवांसि न सृष्टम् वा सूरे दुहिता रुहद्रतम् त्रीणो अश्विना दिव्यानि भेषजा त्रिपार्थिवानि त्रिरुदत्तमद्भ्यः ओमानम् संयोर्ममकाय सूनवे त्रिधातु सर्ववातम् सुभस्पति त्रीणो अश्विनाय यथा दिवे दिवे परित्रिधातु पृथिवीमसायतम् तिश्रूणा सत्या रथ्या परावत आत्मेव वातस्वसराणि गच्छतम् त्रिरश्विना सिन्धुभिः सप्तमातृभिस्त्रयावास्त्रेदाः विश्रितम् तिस्रपृथिवीरुपरि प्रवादिवो नागम् रक्ष्येते द्विविरक्तुभिर्हृतम् क्वत्रे जग्रात्रिभृतो रथस्य क्वत्रयो बन्धुरो ये सनीडा कदा योगो वाजिनो नासवस्य येन यज्ञम् नासत्योपयातः आनासत्या गच्छतम् मूयते हविर्मध्वप्यपदम् मधुपेभिनासभे युगोर्रिपूर्वम् सवितोषसो रथम् मृताय चित्रम् कृतवन्तमिष्यते आनासत्या त्रिभिरेकादशैर्य देवेभिर्यातम् मधुपेयमश्विना प्रायुस्तारिष्टम् लीलवांसि मृक्षतम् सेदतम् द्वेषो भवतम् स चाबुवा आनो अश्विना त्रिभृतारथेनार्वाञ्चम् रयिम् वातम् सुवीरम् शृण्वन्ता वामवसेजो हवीमि भृते च नो भवतम् वाजसातौ 35वां सूक्त। अथ पञ्चत्रिंशं सूक्तम्। वयाम्यग्निम् प्रथमम् स्वस्तये वयामि मित्रा वरुणा विहावसे वयामि रात्रिम् जगतो निवेशनिम् वयामि देवम् सवितारमूतये आकृष्णेन रजसा वर्तमानो निवेशयन्नम् मृदम् मर्त्यम् च हिरण्येन सवितारथेन देवो याति भुवनानि पश्यन् याति देव प्रभता यात्युत्पता याति शुभ्राभ्याम् यजतो हरिभ्याम् आदेवो याति सविता परावतो अपविश्वातुरिता बाधमानः अभिवृतम् कृष्णैर्विश्वरूपम् हिरण्यसम्यम् यजतो प्रियन्तम् अस्माद्रथम् सविता चित्रभानु कृष्णारजांसित विशिम् दधानः विजनाञ्चावासिति पादो वाक्यम् रथम् हिरण्यप्रौगम् वहन्तः सस्वद्विषस्वतुर्देव्यस्योपस्थे विश्वा भुवनानि तस्तुः
तिश्रोद्यावः सवितुर्द्वा उपस्था एकायमस्य भुवने विराशात् आणिम्ररत्यममृतादितस्तुरिह ब्रवीतु यौदच्चिकेतात् विसुपर्णो अन्तरिक्षाण्यख्यद्गभीरवीपासुरः सुनीतः त्वेदानीं सूर्यः कश्चिकेत कथमान्त्यां रश्मिरस्य तताना अष्टव्यख्यत्तगुपपृथिव्या श्रीधन्वयोजना सप्त सिन्धून् हिरण्याक्षस्य विता देवागदरद्रत्नादाशुषे वार्याणि हिरण्यपाणि सविता विचर्षणि रुपेद्या वा पृथिवी अन्तरीयते अपामी वा बाधते वेति सूर्यमपि कृष्णेन रसाद्यां मृणोते हिरण्यस्तो वसुरः सुनीतः सुमृळीतः सौवायात्वर्वाम् अपसेदन् रक्षसो यातु दाननस्ताद्देव प्रतिदोषं गृणानः ये ते पन्था सवितः पूर्यासु हरेण वः सुकृतान्तरिक्षे ते विष्णु अद्य पतिभिः सुखेभिः रक्षा च नो अधि च ब्रूहि देवा। यह 35वां सूक्त समाप्त हुआ।